శ్రీ ఆంజనేయ సహస్రనామ స్తోత్రం. అస్య శ్రీ హనుమత్ సహస్రనామ స్తోత్ర మహామంత్రస్య శ్రీరామచంద్ర ఋషిః అనుష్ఠుప్ ఛందః శ్రీ హనుమాన్ మహారుద్రో దేవతా. హ్రీం శ్రీం హ్రౌం హ్రాం బీజం శ్రీ ఇతి శక్తిః. కిలికిల బుబుబుబు కారణే ఇతి కీలకం. లంకా విధ్వంసనేతి కవచం. మమ సర్వోపద్రవశాంతర్దే మమ సర్వకార్యసిద్ధ్యర్థే జపే వినియోగః. ధ్యానం ప్రతప్త స్వర్ణవర్ణాభం సంరక్తారుణలోచనం సుగ్రీవాదియుతం ధ్యాయేత్ పీతాంబరతమావృతం గోష్పదీకృతవారాసిం పుచ్చమస్తక ఈశ్వరం జ్ఞానముద్రంచ బిభ్రాణం సర్వాలంకారభూషితం వామహస్త సమాకృష్ణ దశస్యాననమండలం ఉద్యద్దక్షిణదోద్దుండం హనుమంతం విచింతయేత్. స్తోత్రం. హనుమాన్ శ్రీప్రదో వాయుపుత్రో రుద్రో నయోజరః అమృత్యుర్వీరవీరచ్చ గ్రామవాసో జనాశ్రయః ధనదో నిర్గుణాకారో వీరో నిధిపతిర్మునిః పింగాక్షో వరదో వాగ్మి సీతాశోక వినాశనః శివః సర్వః పరో వ్యక్తో వ్యక్తావ్యక్తో ధరాధరః పింగకేశః పింగరోమా శృతిగమ్యః సనాతనః అనాదిర్భగవాన్ దివ్యో విశ్వహేతుర్నరాశ్రయః ఆరోగ్యకర్తా విశ్వేశో విశ్వనాథో హరీశ్వరః భర్గో రామో రామభక్తః కళ్యాణప్రకృతీశ్వరః విశ్వంభరో విశ్వమూర్తిర్విశ్వాకారోధ విశ్వపః విశ్వాత్మా విశ్వసేవ్యోధ విశ్వో విశ్వధరో రవిః విశ్వచేష్టో విశ్వగమ్యో విశ్వధ్యేయః కళాధరః లవంగమః కపిశ్రేష్ఠో జ్యేష్ఠో వేద్యో వనేచరః బాలో వృద్ధో యువా తత్వం తత్వగమ్యః సకాహ్యజః అంజనాసూనురవ్యగ్రో గ్రామస్యంతో ధరాధరః భూర్భువః స్మరహర్లోకో జనలోక స్థపో వ్యయః సత్యమోకారగమ్యచ్చ ప్రణవో వ్యాపకోమలః శివధర్మ ప్రతిష్ఠాత రామేష్టః ఫల్గుణప్రియః గోష్పదీకృతవారీశః పూర్ణకామో ధరాపతిః రక్షోఘ్నః పుండరీకాక్షః శరణాగతవత్సలః జానకీ ప్రాణదాతా చ రక్షః ప్రాణాపహారకః పూర్ణః సత్యః పీతవాస దివాకర సమప్రభః ద్రోణహర్తా శక్తినేత శక్తిరాక్షస మారకః అక్షఘ్నో రామదూతచ్చ శాకినీ జీవితహరః బుభూకారహతారాతిర్గర్వపర్వతమర్దనః హేతుస్త్వహేతుః ప్రాంశుచ్చ విశ్వకర్తా జగద్గురుః జగన్నాథో జగన్నేత జగదీశో జనేశ్వరః జగత్శ్రితో హరిః శ్రీశో గరుడస్మయ భంజకః పార్థధ్వజో వాయుపుత్రః సితపుచ్చో మితప్రభః బ్రహ్మపుచ్చః పరబ్రహ్మపుచ్చో రామేష్టకారకః సుగ్రీవాదియుతో జ్ఞాని వానరో వానరేశ్వరః కల్పస్థాయి చిరంజీవి ప్రసన్నచ్చ సదాశివః సన్నతిః సద్గతిః భుక్తిముక్తిదః కీర్తిదాయకః కీర్తిః కీర్తిప్రదశ్చైవ సముద్రః శ్రీపదః శివః ఉదధిక్రమణో దేవః సంసారభయనాశనః వాలిబంధనకృత్ విశ్వజేత విశ్వప్రతిష్ఠితః
लङ्कारी हि कालपुरुषो लङ्केश गृहभञ्जनः भूतवासो वासुदेवो वसुस्त्री भुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रसादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताधा मारोक्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगो लाङ्गुलीमाली लाङ्गूल हतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगीतर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः सूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रच्च कालाग्निप्रलयान्तकः कपिलः कपिसः पुण्यरातिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्यायी ऋषिकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालाच्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमाञ्च धुराराज्यस्तपः साध्यो महेश्वरः जानकी घनशोकोत्ततापहर्ता पराशरः वाग्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्का विदाहकः पुच्छबद्धो यातु धाना रिपुप्रियः छायापहारी भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदा भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भावस्वान् यमो निरुतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविः चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः केतुः मरुद्दाता धाता हर्ता समीरजः मशकीकृतदेवारिर्दैत्यारिमधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वादा हविः कव्यं हव्यवाहः प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उड्डीनोड्डिनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योने जगदन्तो हन्यन्तरः विपाप्मा निष्कलङ्कोऽथ महान् महदङ्कृतिः
खं वायुः पृथ्वी चापो वह्निर्दिक् काल एकलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणाच्छाखेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीधो वेदांगो वेदपारगः प्रतिग्रामस्थितः सज्जः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वारीपतिः किल्किलारावसन्त्रस्त भूतप्रेत पिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् आपस्मारहरः स्मार्ता श्रुतिर्गाधा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म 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 पुरातनः एको नेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिच्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कामो बृहद्यशाः बृहद्धनुर् बृहत्पादो बृहन्मार्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तरास्थितः श्रीसो दिव्यौषधवशः खगः शेखामृगः कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथ्वीपतिः अपराजितो जितारातिः सदानन्दद ईशिता गोपालो गोपतिर्योद्धा कलिः स्पालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताधा तत्त्वज्ञानस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायच्छ मायातीतो विमत्सरः मायानिर्जितरक्षाच्च मायानिर्मितविष्णपः मायाश्रयाच्च निर्लेपो मायानिर्वर्तक सुखी सुखं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सच्चसन्धः शरवः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुः श्रुतिरवः घ्राणं गन्धः स्पर्शनं च स्पर्शो हीङ्कारमानगः नेति नेतीति गम्यच्छ वैकुण्ठभञ्जनप्रियः
गिरीशो गिरिजाकान्तो दूर्वासः कविरङ्गिराः भृगुः वसिष्ठच्यवनो नारदस्तुम्बुरुः हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको याजमानश्च भावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयिता सुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामच्च भक्तकामधुगुत्तमः कामजित् कामदहनः कामः काम्यफलप्रदः मुद्रोपहारी रक्षघ्नः क्षितिभारहरो बलः महानिधिर्महाभागो महाभर्गो महर्दिदः महाकारो महायोगी महातेजा महाद्युतिः नकदंष्ट्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महाकर्म महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्म क्रूरकर्म रत्मनाभः कृतागमः अम्भोधिलङ्घनः सिद्धः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः संकल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तार्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रः सर्वाश्रयः सप्तसौमोपगीतच्च सप्तपातालसंश्रयः सप्तछन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषाः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथ महेश्वरः मेखलीकवची खड्गी ब्राजिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमित पिशाच ग्रहशान्तनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकुच्छचोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्युस्तुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुच्च
मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिच्छाभीष्टदो निष्टनाशनः अर्धोऽनर्थापहारी च समर्थो रामसेवकः अर्धिधन्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः संरक्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो मर्त्यः कूर्मो निधिः शयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्ववासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षच्छ नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकीस्तक्षकस्तदा स्वर्णवर्णो बलाढ्यच्च पुरुजेताघनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रच्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्थपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्य दुःखशान्तनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनाद संहृत राक्षसः क्षरक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः शितिकण्ठच्च सहायः सहायनायकः अस्थूलस्तननुर्भर्गो देवसंस्कृतिनाशनः अध्यात्मविद्यासारथ्याप्यध्यात्मा कुशलः सुधीः अकल्मषः सच्चहेतुः सच्चदः सच्चगोचरः सच्चगर्भः सच्चरूपः सच्चः सच्चपराक्रमः अञ्जनाप्राणलिङ्गच्छ वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपच्छिद्ररूपदृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्टः कुण्डलीचित्रमाली योगविदां वरः विपचित्कविरानन्दविग्रहो नल्पनाशनः
फाल्गुनी सूनुरव्याग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोगिनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णु रोचिष्णुः ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुकृत् वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागः स्तुतिप्रियः नागकन्या भयध्वंसी कृतपूर्णः कपालभृत् अनुकूलो क्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्रयक्षः प्रभुदृढः अष्टाङ्गयोगफलभूः सत्यसन्धः पुरुष्ठुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनोध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धः प्रमोद आनन्दः सप्तजिह्वपतिर्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वरलोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिः अनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः सर्वसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियः स्वतन्त्रच्च मेखली डमरुप्रियः लोहितांगः समिद्वह्निः षट्कृतुः सर्व ईश्वरः फलभुक्फलहस्तच्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोद्धः पञ्चविंशति तत्त्वज्ञास्थाकरो ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः ऊर्जः स्वामी जलस्वामी शूलीमाली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्य विभूषणः वनमाली शुभांगच्च श्वेतः श्वेतांबरो युवा जयो जेयपरिवारः सहस्रवदनः कविः साकिनी ढाकिनी यक्षरक्षो भूतप्रभञ्जनः सज्जो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवंगमः चतुर्नवतिमन्त्रज्ञः पौलस्य बलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गद
प्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुग्रच्छकामधुक् सदा गतिरात्मरिस्वारामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गच्छ शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावार गतिर्गुरुः तारको भगवांस्त्राता स्वस्तिधाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीरामपादसेवा दुरन्धरः इदं सहस्रं तु योधिते पृच्छाहं नरः दुःखौघा नश्यते क्षिप्रं सम्पत्तिः वर्धते चिरम् वत्स्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राच्च राजकीयाच्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम् त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय पृच्छाहं यः पठेन् नरः ऐहिकामुष्मिकान् सोऽपि लभते नात्र संशयः संग्रामे सन्निविष्टानां वैरीविद्रावणं भवेत् ज्वर आपस्मरशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणाम् या इदं पठते नित्यं पाठयेद्वा समाहितः सर्वान् कामनावाप्नोति वायुपुत्र प्रसादतः इति श्री हनुमत्सहस्रनाम स्तोत्रम्।